श्रीगुरुभ्यो नमः। हरि ओम्। प्राक्कक्षायां तिङुपात्तसङ्ख्यान्वयित्वं प्रथमप्रयोजकं भवति इति नैयायिकैः निरूपितमासीत्। तथा स्वीक्रियते चेत् तत्र कृत्प्रत्ययस्थले अनुपपत्तिरस्ति, तत्र सङ्ख्यायाः भेदानं नास्ति। निपातस्थले च अनुपपत्तिर्भवति। तद्वारणार्थं परिष्कारान्तरमाद्रियते चेत् चैत्रः एव गच्छति मैत्रः इत्यस्मिन् स्थलेपि दोषः भवति। तत्रापि चैत्रगतप्रथमायाः उपपादकः कः, प्रयोजकः कः इति निरूपणं न कृतं भवति, व्यव्याप्तं भवति इति अंशः निरूपितः। तत्र इदानीं व्याख्यानं तद्दूषयति। तद्दूषयति नाम आख्यातोपात्त न आख्यातं न तिमुपात्तसङ्ख्यान्वयित्वं प्रथमप्रयोजकम् इति यः नियमः उक्तः तस्य पक्षस्य दूषणमभिधीयते तथात्वे इति। कर्त्रादिगतसङ्ख्या अभिधान अनभिधानयोः प्रथमादिप्रयोजकत्वे इत्यर्थः। तथात्वे नाम कर्त्रादिगतसङ्ख्या अभिधान अनभिधानयोः अभिधानं प्रथमप्रयोजकम्, अनभिधानं द्वितीयादिप्रयोजकम् इत्येवं स्वीक्रियते चेत् तिङां कर्त्रादिगतसङ्ख्यावाचित्वेन चैत्रः पचति, चैत्रेण तण्डुलः पच्यते इत्यादौ तद्व्यवस्थायाः उपपादयितुं शक्यत्वेपि कृत्प्रत्ययानां सङ्ख्यावाचकत्व अभावात् तत्र सा व्यवस्था न उपपादयितुं शक्यते इत्याह चैत्रेण पाचकस्य इत्येवम्। यत्पूर्वं भवता प्रदर्शितं चैत्रः पचति, चैत्रेण पच्यते इत्यादि, तत्र कर्त्रादिगतसङ्ख्यावाचित्वमस्ति तिङां। तिङ्स्थले श्रमः न भवति। यतोहि तिङां कर्त्रादिगतसङ्ख्यावाचित्वं व्युत्पत्तिसिद्धम् अत्र द्वेकयोर्द्विवचनैकवचने इत्यादि सूत्रेण तद् इष्यते एव। अतः चैत्रः पचति, चैत्रेण तण्डुलः पच्यते इत्यादौ तद्व्यवस्थायाः उपपादयितुं शक्यत्वेपि तत्र भवदुक्तं घटते, परन्तु कृत्प्रत्ययानां णुल् इत्यादीनां सङ्ख्यावाचकत्वं नास्ति। प्रत्ययानाम् एतेषां कृत्प्रत्ययानां सङ्ख्याबोधकत्वं नास्ति। विभक्तेः एव विभक्तेर्नाम सुप् तिङ् विभक्तेः एव सङ्ख्याबोधकत्वं कृतादीनां नास्ति। तत्र सा व्यवस्था न उपपादयितुं शक्यते। सा व्यवस्था नाम अत्र पुनः प्रथमा क्व प्रथमा क्व द्वितीया इत्येवं व्यवस्था नोपपादयितुं शक्यते इति वक्तुं चैत्रेण पाचकस्य इति दृष्टान्तः दर्शितः। पाचकशब्दे कर्तरि अकः नुल् प्रत्ययः तत्र स्थाने अकः भवति। तेन सङ्ख्यायाः अबोधनात्, तेन नाम तेन प्रत्ययेन, अक इति प्रत्ययेन सङ्ख्यायाः अबोधनात् पाककर्तरि चैत्रे अनभिहित अधिकारीया तृतीया प्रसज्यते इत्यर्थः। तत्र पाककर्ता वस्तुतः चैत्रः अस्ति। तत्र चैत्रे चैत्रे अनभिहित अधिकारीया तृतीया, अनभिहिते कर्तृकरणयोस्तृतीय इत्यनेन सूत्रेण तत्र तृतीया स्यात्, यतोहि तद्गतसङ्ख्यायाः अभिधानं नास्ति इत्येवम्। कर्मकृत् स्थले दोषमाः। कर्मबोधकः यः कृत् प्रत्ययः ओदनं पक्वस्य विक्लत्तिः इति तत्र कर्मस्थलम् अभिप्रेत्य पचेः कर्मणि क्तः, पच धातोः कर्मबोधने क्तप्रत्ययः कृतः, कर्मणि बोधनीये क्तप्रत्ययः कृत् प्रत्ययः। तेन सङ्ख्यायाः अनभिधानात्, तेन नाम क्तप्रत्ययेन सङ्ख्यायाः अभिधानं नास्ति। अतः पच्यर्थकर्मणि पच धातोः यः अर्थः तस्य यत् कर्म ओदनः, तत्र ओदने द्वितीया स्यात्, ओदनं पक्वस्य इत्येवं स्यात्। तदेतदुपपादयति कृत् प्रत्ययेन सङ्ख्यायाः कर्तृकर्मगतसङ्ख्यायाः अनुक्तत्वादित्येवम्। अनुक्तत्वादिति कर्तरि कृते तयोरेव कृत्यक्तखलर्थाः इत्यनुशासनात् कृत्प्रत्ययानां कर्तृकर्मवाचित्वेपि तद्गतसङ्ख्यायास्तेन अनभिधानात् तस्य सङ्ख्यावाचित्वे शास्त्रव्यापाराभावादिति भावः। अनेन पदेन एतत् सङ्ख्या बुध्यते इति तु अनुभवानुरोधेन शास्त्रानुरोधेन निर्णेयम्। अत्र तावत् अनुभवोऽपि नास्ति, शास्त्रमपि नास्ति। कर्तरि कृत इत्यनेन कृत्प्रत्ययस्य कर्तृबोधकत्वं सिद्ध्यति अनेन सूत्रेण। तयोरेव कृत्यक्तखलर्थाः इत्यनुशासनात्। तत्र तयोरेव भावकर्मणोरेव, भावे कर्मणि च
कृत्यप्रत्ययाः कृतप्रत्ययः खलर्थाः प्रत्ययाः भावे कर्मणि च स्युः इत्यनुशासनात् कृत्प्रत्ययानां कदाचित् कर्तृ कदाचित् नाम स्थलविशेषे कर्तृबोधकत्वं केषाञ्चित् कर्मबोधकत्वमित्येवम् अस्ति चेदपि तद्गतसङ्ख्यायाः तेन अभिधानं भवति इत्यत्र सूत्रप्रमाणं न भवति। तस्य संख्यावाचित्वे शास्त्रव्यापारो नास्ति अनुभवोऽपि तथा नास्ति इत्येवम्। इष्टप्रयोग असिद्धिरपि दोषः इत्याह चैत्रस्य पाचकस्य पुत्रः इति इष्टः प्रयोगः तन्न स्यात्। कृत्प्रत्ययेन इव निपातेनापि संख्यायाः अनभिधानात् तत्रापि प्रथम अनापत्तिस्तवमते इत्याह विषवृक्षोऽपि कृत्प्रत्ययस्थले दोषः अभिहितः इदानीं निपातस्थले दोषः अभिधीयते इत्येवम्। तत्र कृत्प्रत्ययेन यथा संख्यायाः बोधो नास्ति तद्वन्निपातेनापि संख्यायाः बोधो न भवति अनभिधानात्। प्रथमा तत्रापि न स्यात् विषवृक्षः इति प्रथमा न स्यात् विषवृक्षोऽपि। प्रथम अनापत्तेश्च इति असाम्प्रतमिति निपातेन विषवृक्षरूपकर्मगतसंख्यायाः अनभिधानात् अभिहितत्वनिबन्धनप्रथमायाः अनापत्तिः। तत्र असाम्प्रतमिति निपातः नाम असाम्प्रतं नाम साम्प्रतमिति मूलभूतः निपातः साम्प्रतमिति निपातः अनन्तरं नैस् समासः क्रियते असाम्प्रतमिति जातं। तेन निपातेन विषवृक्षरूपकर्मगतसंख्यायाः अनभिधानात् तत्र कर्म अस्ति विषवृक्षः विषवृक्षं वर्धयित्वा छेदनम् इत्येवं विषवृक्षस्य छेदनं विषवृक्षः कर्म अस्ति विषवृक्षं संवर्ध्य छिनत्ति इति न युज्यते अत्र कर्मत्वं स्पष्टं प्रतीयते अतः तद्गतसंख्या निपातेन तु न बुध्यते अतः अभिहितत्वनिबन्धनप्रथमायाः नापत्तिः संख्या यत्र अभिहिति यद्गतसंख्या अभिहिता तत्र प्रथम इति अतः अभिहितत्वनिबन्धन अभिहितत्वप्रयुक्ताया प्रथमा सा अत्र न स्यात् किञ्च तृतीया विधायके अनभिहिते कर्तरि इति पदे लक्षणापत्तिर इति भावः तत्र इदम् अस्य मते इदमपि अत्र दूषणं वक्तुं शक्यते अस्मिन् मते संख्या तिङुपात्तसंख्या अभिधानम् अन्वयित्वम् अन्वयित्वम् इत्येवम् इत्यादि तत्र अनभिहिते इत्यनेन सामान्यतः अनभिहिते कर्तरि तृतीया इत्येवम् अनभिहिते इति सूत्रं कर्मणि द्वितीया इति तत्र सर्वत्र सूत्रम् अनुवर्तते अनभिहिते कर्मणि द्वितीया इत्येवं तत्र अनभिहिते कर्मणि अनभिहिते इत्येवं तत्र पुनः लक्षणा स्यात् कर्मगतसंख्यायाम् अनभिहितायाम् कर्तृकरणयोस्तृतीये इत्यत्राप्यनभिहिते अनुषज्यते अतः कर्तृकर्मणोः अनभिहितयोः तृतीये इति भवति तत्र कर्तृसंख्या इत्येवं कर्तृशब्दस्य कर्तृगतसंख्या इत्येवं तत्र लक्षणीयं भवति इति लक्षणापत्तिरपि सूत्रे लक्षणा स्यात् इत्येवम् आपत्तिः इत्ययमपि दोषः अस्मिन् पक्षे अस्ति इत्येवं नैयायिकः प्रकारान्तरेण पर्यनुयुङ्क्ते समाधानम् इच्छति न चेति उभयमपि मया स्वीक्रियते अन्यतरत् स्वीक्रियते तिङ्स्थले कर्तृकर्मगतसंख्या अभिधान अनभिधानाभ्यां तद्व्यवस्था प्रथम तृतीयादि व्यवस्था इदानीं सम्प्रति निरूपितः पूर्वं कृन्निपातस्थले तु कर्तृकर्म अभिधान अनभिधानाभ्यां तद्व्यवस्था इति न क्वापि दोषः इति भावः कृत् निपातस्थले चैत्रस्य पाचकस्य पुत्रः इति ओदनस्य पक्वस्य इत्यस्मिन् स्थले वा भवतु अथवा विषवृक्षोऽपि संवर्ध्य इत्यस्मिन् स्थले कृन्निपातस्थले कर्तृकर्म अभिधान अनभिधान कर्तृकर्म अन्यतर अभिधानमस्ति चेत् प्रथम अनभिधानमस्ति चेत् द्वितीयादि विभक्तिः इत्येवं व्यवस्था भवतु अतः क्वचिदपि दोषो नास्ति इत्येवं तत्र पूर्वोक्तस्थले चैत्रस्य पाचकस्य पुत्रः इत्यादौ तत्र नाम एवं कृत्प्रत्ययेन अकप्रभृति कृत्प्रत्ययेन कृतप्रत्ययः इत्येवं यावन्तः कृत्प्रत्ययः वर्तन्ते तत्र कृत्प्रत्ययेन अनन्तरं निपातेन साम्प्रतमिति असाम्प्रतमित्यस्ति साम्प्रतमित्यादि निपातेन इति निपातेन च प्रथमा सिद्धिः विषवृक्षोऽपि इत्यत्र प्रथमा साधयितुं शक्यते इत्येवं
चैत्रस्य पाचकस्य पुत्रः इत्यत्र कृत अभिधानात् तृतीयायाः अप्रवृत्त्या विशेष्यानुरोधः षष्ठी च सिद्ध्यते। अत्र प्रथमा सिद्धिरित्युक्तं विषवृक्षः इत्यत्र प्रथमा सिद्धिः उपपादयितुं शक्यते, परन्तु चैत्रस्य पाचकस्य इत्यत्र प्रथमा वक्तुं न शक्यते, तदर्थमुच्यते। अत्र कृता अभिधानमस्ति, कृत्प्रत्ययेन कर्तुरभिधानमस्ति इति कृत्वा अभिहितत्वात् प्रथमा प्राप्ता, तृतीयायाः प्रसक्तिर्नास्ति, तृतीयायाः अप्रवृत्तिः सुलभतया उपपादयितुं शक्यते अभिधानमस्ति इति कृत्वा। इदानीं पुनः तर्हि प्रथमा स्यादिति चेत् तत्र विशेष्यः पाचकः सः षष्ठ्यन्ततया अस्ति इति कृत्वा विशेष्यनिघ्नत्वात् चैत्रस्यापि तत्र षष्ठी सिद्ध्यति इत्येवम्। उक्तार्थस्य सूत्रारूढत्वं दर्शयति। सूत्रारूढत्वं नाम तद् लक्षणादिना विवक्तव्यं। सूत्रारूढत्वं दर्शयति संख्याकर्त्रादि इत्येवं। लक्ष्यानुरोधाच्च व्यवस्था बोध्या। क्वचित् संख्याभिधानं क्वचित् कर्त्राद्यभिधानम् इत्येवं लक्ष्यानुरोधेन। तिङ्स्थले संख्या, कृत्स्थले कर्त्रादि इत्येवम्। इव शब्दसमभिव्याहारे दोषतादवस्थ्यम् इत्याह तथात्वेपि। एवं स्वीक्रियते अन्यतरत् इत्येवं स्वीक्रियते चेदपि चैत्रः इव मैत्रो गच्छति इत्यत्र दोषः अस्ति। अन्यतर अनभिधाने तृतीयादिरित्यर्थस्वीकारेण निरुक्तदोषवारणेऽपि अन्यतर अनभिधाने तृतीयादिः इति भवता स्वीकृतं। पूर्वोक्तषु सर्वेषु स्थलेषु वारणं भवति, तथापि अत्र दोषः अस्ति। प्रथम अनापत्तेः इति गच्छति इति तिङ् उपमेयगतसंख्या अभिधीयते, अतस्तत्र प्रथमा सिद्ध्यति। उपमानगतसंख्यायाः तेन अनभिधानात् प्रथम अनापत्तिरिति भावः। गच्छति तत्र चैत्रः इव, चैत्रः उपमानं चैत्रः मैत्रः इत्येव वाक्यं वा कथमस्ति? चैत्रः इव एव। चैत्रः उपमानमस्ति, मैत्रः उपमेयः अस्ति। अतः उपमेयगतसंख्या तिङ् अभिधीयते। मैत्रः गच्छति, उपमेयगतसंख्या अभिधीयते इति मैत्रः इत्यत्र प्रथमा युज्यते, अतस्तत्र प्रथमा सिद्ध्यति। परन्तु उपमानगतसंख्या चैत्रः इव इत्यत्र चैत्रः उपमानं, तद्गतसंख्या तु न बुध्यते, अतः तत्र प्रथमा न स्यात् इति भावः। तदाह गच्छति इति तिङ् इति। मतान्तरोपपादनं खण्डनं च। यत्तु कृत्यनभिधाने तृतीया, फल अनभिधाने द्वितीया, अभिधाने तु सर्वत्र प्रथमा इति मतं, तदपि न। मतान्तरमत्र निरूप्यते। तिङुपात्तसंख्यान्वयित्वमिति पक्षः समाप्तः। इदानीं मतान्तरं। कृत्यनभिधाने तृतीया, आख्यातेन यत्र कृतिः न अभिधीयते, कर्तरिप्रयोगे आख्यातेन कृतिः अभिधीयते, कृतौ शक्तिः अस्ति इति। कर्मणि प्रयोगे आख्यातेन कृतिर्नाभिधीयते, अपि तु तत्र फले लक्षणा स्वीक्रियते। कर्मणि प्रयोगे आख्यातस्य कर्मणि लक्षणा, कृतिः नाभिधीयते इति स्थितिः। कुतः? तत्र कृत्यनभिधानम् अस्ति इति कृत्वा तत्र तृतीया, कृत्यनभिधाने तृतीया। गम्यते इत्यत्र कृतिर्नाभिधीयते इति तृतीया भवति, चैत्रेण गम्यते। फल अनभिधाने द्वितीया, गच्छति इत्यस्मिन् स्थले फलं नाभिधीयते, तत्र कृतिरेव अभिधीयते इति कृत्वा तत्र ग्रामं गच्छति इत्यत्र अनभिधानमस्ति इति द्वितीये। अभिधाने तु सर्वत्र प्रथमा इति मतं। कृतिः यदि अभिधीयते तत्र प्रथमा, चैत्रः गच्छति तत्र प्रथमा, कृतेः अभिधानमस्ति इति कृत्वा। फलम् अभिहितं गम्यते इत्यत्र फलस्य अभिधानमस्ति इति कृत्वा ग्रामः गम्यते इति प्रथमा भवति इत्येवम्। अतः कृत्यनभिधाने कृत्याश्रय यः भवति तत्र तृतीया, फलानभिधाने फलाश्रयः यः अस्ति तत्र द्वितीया, अभिधाने कृति फल अन्यतर कस्यचित् अभिधानमस्ति चेत् तत्तदाश्रयस्य प्रथमा भवति इत्येवम्। इति यन्मतं तदपि न। भावाख्याते भावनाभिधानेन प्रथमापत्तेः, सुप्यते इति भावाख्यातं, तत्र भावनायाः अभिधानमस्ति स्वापानुकूलकृतिः इति वक्तुं शक्यते। स्वापानुकूलकृतिः इति सम्भाव्यते मीमांसकमते, इदमग्रे व्यवस्थाप्यते।
तत्र स्वापानुकूल तत्रापि भावनायाः अभिधानमस्ति इति प्रथमा तत्र स्यादेव। यतोहि कृतेरभ्युधानमस्ति तत्रापि इति तत्रापि प्रथमा स्यात् भावाख्याते। अभिधाने तु प्रथम इत्युक्तं, कृत्यभिधानं तत्राप्यस्ति। चैत्रेण सुप्यते इत्यत्र चैत्रः सुप्यते इति स्यात्, अनिष्टं रूपं स्यात्। तत्र स्वापानुकूलकृतिरेव नास्ति इति वक्तुं न शक्यते, अग्रे व्यवस्थाप्यते। यदि तत्र इदं विश्वासो नास्ति, तत्र अन्यद् उच्यते दूषणं। कर्माख्यातेऽपि क्रियते इति विवरणानुरोधेन कृतिवाचित्वस्य आवश्यकत्वात् प्रथमापत्तेश्च। भावाख्यातस्थले भावना अभिधीयते, स्वापानुकूलकृतिः न स्वीक्रियते, युक्तिविरुद्धः अयम् अंशः इत्यादि उच्यते चेत् अग्रे व्यवस्थाप्यते चेदपि दूषणान्तरं स्पष्टप्रतिपत्त्यर्थं दूषणान्तरम् उच्यते। कर्माख्यातेऽपि गम्यते इत्यत्र इत्यस्य यदि विवरणं क्रियते, गमनं क्रियते इति भवति। गम्यते कर्माख्यातस्थले गम्यते इत्यत्र गमनं क्रियते इति क्रियते इत्यनेन विवरणमस्ति अस्ति। तस्मात् तत्रापि कृतिः इत्यर्थः स्वीकार्यः एव। यथा गच्छति गमनं करोति, क्रिया आख्यातस्य विवरणमस्ति इति कृत्वा आख्यातस्य कृतिबोधकत्वं स्वीक्रियते चेत् गम्यते गमनं क्रियते, तत्रापि क्रियाविवरणमस्ति, अतः तत्रापि कृतेः बोधः अवश्यं भावी अस्ति। अतः कर्माख्यातेऽपि क्रियते इति विवरणानुरोधेन कृतिवाचित्वस्य आवश्यकत्वात्। कृतिवाचित्वं तत्र स्वीक्रियते एव, परन्तु अभिप्रायः कः? कृतिबोधः अपि भवति, शाब्दबोधेऽपि कृतिर्भासते इत्येवम्। अतः तद्वाचित्वमपि आवश्यकत्वात् प्रथमापत्तेश्च तत्रापि कृत्यभिधानमस्ति, प्रथमा च तत्र स्यादेव। तत्र चैत्रः गम्यते इति स्यात्, चैत्रः गम्यते इति स्यात् इति अत्र मतम् एकं निरूपितं। तस्य दूषणमुच्यते। प्रकारान्तरं दूषयति यत्विति। कर्माख्यातस्य कृतिवाचित्वाद् आह कृत्यनभिधाने इति न क्षन्तव्यः, कर्त्राख्यातस्य कृतिवाचित्वात् कृत्यनभिधाने। यथा चैत्रेण तण्डुलः पच्यते इत्यत्र कृतेरनभिधानात् तृतीया। तत्र दृष्टान्तः, चैत्रेण तण्डुलः पच्यते इत्यत्र कृतेरभिधानं नास्ति, पच्यते इत्यत्र कृतेरभिधानं नास्ति इति कृत्वा तत्र चैत्रेण इति तृतीया भवति। कर्माख्यातस्य फलवाचित्वादः फल अनभिधाने इति। कर्माख्यात् गम्यते इत्यादौ तत्र फलं बुध्यते। तत् यदि न अभिधीयते तर्हि तत्र द्वितीया भवति। यथा चैत्रस्तण्डुलं पचति, पचति इति कर्तरि अस्ति, अतः तत्र कर्मणः अभिधानं नास्ति, अतः तण्डुलम् इति प्रथमा भवति। न क्षन्तव्यः, द्वितीया भवति। अनभिधाने द्वितीया। तण्डुलम् इति अनभिधानमस्ति इति कृत्वा फल अनभिधानमस्ति इति कृत्वा पचति इत्यत्र फलस्य अनभिधानात् तण्डुलम् इत्यत्र द्वितीया भवति। प्रथमैव इति कर्माख्याते ओदनात्, कर्त्राख्याते चैत्रादेश्च प्रथमा एव। कर्माख्याते तत्र पच्यते तण्डुलः इत्यत्र कर्माख्याते ओदन शब्दात् ओदनः पच्यते इति वा स्वीक्रियतां, तत्र ओदनानन्तरं प्रथमा भवति। कर्त्राख्याते चैत्रादेश्च चैत्रः पचति इत्यत्र तत्र कृत्यभिधानमस्ति इति कृत्वा कर्त्राख्याते चैत्रादनन्तरं प्रथमा। कर्माख्यातस्थले कर्मणः फलस्य अभिधानमस्ति इति कृत्वा फलाश्रये ओदने प्रथमा भवति, ओदनवाचकशब्दादनन्तरं प्रथमा भवति इत्येवं वक्तुं शक्यते इति मतम् इति। इदञ्च तिङ्मात्रविषयकम्। इदानीं यद् निरूपितं तिङ्स्थलेव निरूपितं, कृत्स्थले वा निपातस्थले वा अत्र निरूपणं न कृतं। कृदादिविषये तु प्रकारान्तरम् अन्वेष्टव्यम् अस्मिन् स्थले। यथा पूर्वम् उक्तं कर्तृ अभिधानम् अनभिधानम् इत्यादिकमपि तत्र वक्तव्यम् इति। प्रकारान्तरं तत्राप्यन्वेष्टव्यमेव इति बोध्यम्। तत्र उच्यते भावाख्याते दूषणम् अभिधीयते। भावाख्याते चैत्रेण सुप्यते शय्यते इत्यादौ भावाख्यातं सुप्यते शय्यते। भावनाभिधानेन इति सुप्यते स्वापः क्रियते, शयनं क्रियते इति करोति न विवरणात् भावाख्यातस्यापि कृतिरूपभावना अभिधायित्वमस्त्येव इति भावः।
स्पष्टीभविष्यते च इदमुपरिष्टात्। अग्रे अयम् अंशः व्यवस्थाप्यते। तत्रापि कृतिः अस्त्येव, कृतिर्भासते एव। अतः तत्र किं स्यात्? कृत्यभिधानमस्ति इति कृत्वा प्रथमा स्यात्। कर्माख्यातेऽपि पच्यते चैत्रेण तण्डुलः इत्यादौ तिङ् फलमात्रमुच्यते इति प्राञ्चः नैयायिकाः आशयन्ते। फलमात्रं तत्र बुध्यते, कृतेर्बोधो नास्ति। तत्रापि कृतेरभिधानात् दोषतादवस्थ्यम् इत्यभिप्रैति ग्रन्थकारः। तत्रापि कृतेः बोधः इष्यते, करोति न विवरणं दृश्यते इति कृत्वा। तथा च अनभिहिते कर्मणि द्वितीय, कर्तृकरणयोस्तृतीय इत्यादि ऋष्यनुभवसिद्ध अभिधान अनभिधान व्यवस्था नैयायिकमते न घटते। अनभिहिते कर्मणि द्वितीय, अनभिहिते कर्मणि द्वितीय, अनभिहितयोः कर्तृकरणयोस्तृतीय इत्यादि ऋष्यनुभवसिद्ध अभिधान अनभिधान व्यवस्थाया अस्ति, सा नैयायिकमते न घटते। अतस्तन्मतमयुक्तमिति प्रकृतप्रघट्टकारः। एतावत्पर्यन्तं तेषां मते दूषणम् अभिहितमस्ति। इदानीं स्वमते निरूप्यते। स्वमते उक्तदोषवारणम्। अस्मन्मते तु सत्यपि तिङः भावनावाचित्वे वक्ष्यमाणरीत्या कर्त्रादेरपि लक्षणया अभिधानात् कृत्प्रत्ययेन साम्प्रतमिति निपातेन च शक्त्यैव कर्त्राद्यभिधानात् सर्वत्र प्रथमोपपत्तिः। अस्मन्मते परमते दूषणमभिहितम्। इदं दूषणं मीमांसकेन कथं वार्यते? अस्मन्मते अयं दोषः न भवति इति वक्तव्यं किल। अतस्तदर्थमुच्यते। सत्यपि तिङः भावनावाचित्वे लाघवाद्यनुरोधेन तिङः विवरणाद्यनुरोधेन च तिङः भावनावाचित्वं स्वीक्रियते, कृतिवाचित्वमेव स्वीक्रियते। तिङः वैयाकरणमतरीत्या कर्तरि वा कर्मणि वा शक्तिर्न स्वीक्रियते, भावनावाचित्वमेव। तथापि वक्ष्यमाणरीत्या कर्त्रादेरपि लक्षणया अभिधानात्। अग्रे कर्तरि लक्षणं व्यवस्थाप्यते, तदर्थमेकं प्रकरणमेव अस्ति। तत्र वक्ष्यमाणयुक्त्या कर्तरि कर्मणि च तत्र लक्षणा स्वीक्रियते। आख्यातस्य कर्तरि प्रयोगे कर्तरि लक्षणा, कर्मणि प्रयोगे कर्मणि लक्षण इत्येवं स्वीक्रियते। लक्षणया कर्त्रादेः अतः मया तत्र कर्तृभिधानं कर्तुः अभिधाने सति कर्तृवाचकादनन्तरं प्रथमा, अनभिधाने तु तृतीयादिविभक्तिः इत्येवं मया वक्तुं शक्यते। यतोहि मया शक्त्या न स्वीक्रियते चेदपि लक्षणया तु अभिधानं स्वीक्रियते एव इत्येवम् अभिप्रायः इति सामान्यतः। अत्र उदाहरणं वक्तव्यं चेत् चैत्रः ग्रामं गच्छति इत्यत्र गच्छति इति आख्यातेन कृति शक्तेनापि आख्यातेन कर्तरि लक्षणा स्वीक्रियते इति कृत्वा कर्तुः अभिधानमस्ति। अभिधानमस्ति इति कृत्वा चैत्रवाचक नाम कर्तृवाचकशब्दः चैत्रशब्दः ततः प्रथमा भवति, अभिधानमस्ति इति। कर्मणः अभिधानं नास्ति इति कृत्वा ग्रामं गच्छति इत्यत्र ग्रामपदादनन्तरं द्वितीया भवति इत्येवं। चैत्रेण ग्रामः गम्यते इत्यस्मिन् स्थले तु गम्यते इत्याख्यातेन कर्मणि लक्षणा स्वीक्रियते। अतः तत्र कर्मणः अभिधानमस्ति इति कृत्वा कर्मवाचकपदादनन्तरं ग्रामः इत्यत्र प्रथमा भवति। कर्तुः अभिधानं नास्ति इति कृत्वा अनभिहिते कर्तरि तृतीया भवति। चैत्रेण ग्रामः इत्यत्र तृतीया भवति इत्येवम् उपपादनं कर्तुं शक्यते। अन्य स्थलान्तरे यद्दूषणमुक्तं चैत्रस्य पाचकस्य पुत्रः इत्यत्र दोषः आपादितः, ओदनस्य पक्वस्य इत्यस्मिन् स्थले च, अनन्तरं निपातस्थले विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतमिति तत्र का गतिः इत्येतदर्थमुक्तं। कृत्प्रत्ययेन साम्प्रतमिति निपातेन च शक्त्यैव कर्त्राद्यभिधानात् सर्वत्र प्रथमोपपत्तिः। तिङ्स्थले लक्षणयाभिधानं, कृत् साम्प्रतमित्यादिस्थले शक्त्यैव कर्त्राद्यभिधानमस्ति। यथा ओदनस्य पाचकस्य इत्यस्मिन् स्थले नुल् प्रत्ययस्य शक्त्यैव कर्तृबोधकत्वम् अस्ति, कर्तुः अभिधानमस्ति तत्र। इदं सर्वेषां नैयायिकानामपि अस्ति एव, विशेषतः इदं नास्ति। अतः तत्र
चैत्रस्य इत्यस्मिन् स्थले तृतीयविभक्तिर्न भवति, कर्तुरभिधानमस्ति। प्रथमा स्यात् इति विशेष्य पाचकस्य इति षष्ठी अस्ति इति कृत्वा अत्रापि षष्ठी भवति। अनन्तरम् ओदनस्य पक्वस्य इत्यस्मिन् स्थलेपि पक्वमित्यत्र कृतप्रत्ययस्य कृतप्रत्ययेन तत्र कर्मणः अभिधानमस्ति इति कृत्वा कर्मवाचकत्वमस्ति इति कृत्वा कर्मणः अभिधानमस्ति, तस्मात् तत्र द्वितीया न भवति। प्रथमा स्यादिति चेत् तत्र विशेष्यवाचकशब्दः षष्ठ्यन्ततया अस्ति इति कृत्वा अत्रापि षष्ठी स्यात्। अतः तत्रापि अनिष्टं रूपं वारयितुं शक्यते इति एकम्। अनन्तरं विषवृक्षोऽपि संवर्धे इत्यत्र साम्प्रतमिति यः निपातः तेन शक्त्यैव कर्मणः अभिधानमस्ति। साम्प्रतमिति युज्यते इत्यस्मिन् अर्थे अस्ति। तत्र कर्मणः अभिधानं शक्त्यैव वर्तते इति कृत्वा अभिहित कर्म अभिहितमस्ति इति कृत्वा तत्र यत् कर्मवाचकशब्दः यः शब्दः विषवृक्षशब्दः तदुत्तरकाले प्रथमा भवति। अतः तत्र कर्त्राद्यभिधानात् सर्वत्र प्रथमोपपत्तिः। सर्वत्र प्रथमोपपत्तिर्नाम चैत्रस्य पाचकस्य इत्यत्र प्रथमा नास्ति। विषवृक्षोऽपि संवर्ध्य ओदनः पक्वः चैत्रः पाचकः इत्यादिषु स्थलेषु प्रथम उपपादयितुं शक्यते। निपातेन कथं तत्र शक्त्या अभिधानम् इति चेत् तदर्थमुच्यते साम्प्रतमिति निपातेन योग्यः इत्यर्थकेन कर्म अभिधानात्। साम्प्रतमिति निपातस्य योग्यः इत्यर्थः। अतः तत्र कर्मणः अभिधानमस्ति। योग्य इति शब्द पर्यायशब्दः अस्ति साम्प्रतमिति निपातः। योग्यशब्दस्य कर्म बोधकत्वमस्ति वाचकत्वमस्ति चेत् साम्प्रतमिति निपातस्यापि कर्माभिवाचकत्वं भवति। अतः तत्र कर्मणः शक्त्यैव अभिधानमस्ति इति वक्तुं शक्यते। एतावत्पर्यन्तं नैयायिकेनापि वारणं कृतमस्ति नियमद्वयं नाम अन्यतरत् इत्यादि स्वीकृत्य। तस्य क्व श्रमः आसीत्? चैत्रः इव मैत्रो गच्छति इत्यत्र श्रमः आसीत्। तत्र मीमांसकानां का गतिः? एतावत्पर्यन्तु नैयायिकेनापि वारणमुक्तं। नैयायिकस्य चैत्रः इव मैत्रो गच्छति इति श्रमः आसीत्। तत्र मीमांसकेन कथं वार्यते इति चेत् तदर्थमुच्यते चैत्रः इव इत्यादावपि इव शब्देन गमनकर्तृत्वरूपसादृश्याभिधानात् कर्तृभिधानम्। चैत्रः इव मैत्रो गच्छति, गच्छति इत्यनेन मैत्र नाम कर्तुः अभिधानमस्ति इति कृत्वा मैत्रवाचकपदादनन्तरं प्रथमा सेत्स्यति। चैत्रपदादनन्तरं प्रथमा कथमिति प्रश्नः। तत्र इव शब्दः यः अस्ति निपातः यः वर्तते तस्य गमनकर्तृत्वरूपसादृश्यबोधकत्वम् अस्ति। सादृश्यमित्येतावन्मात्रं न, कीदृशं सादृश्यं बुध्यते? गच्छति पदसमभिव्याहारात् गमनकर्तृत्वरूपमेव सादृश्यं तत्र इव इति शब्देन बुध्यते। तर्हि इव शब्देन कर्तृत्वरूप नाम कर्तृ अभिधानं जातं गमनकर्तृत्वरूपसादृश्यं चेत् कर्तुः अभिधानमस्ति। अतः तत्र चैत्र कर्तुः अभिधानमस्ति इति कृत्वा तादृशकर्तृवाचकशब्दः चैत्रशब्दः तदुत्तरकाले प्रथमा सुलभतया वक्तुं शक्यते। चैत्रः इव इत्यादावपि इव शब्देन गमनकर्तृत्वरूपसादृश्याभिधानात् कर्तृत्वरूपसादृश्यम् इत्यनेन कर्तृभिधानं भवति इति द्योत्यते। इदं चैत्रः इव मैत्रः गच्छति इत्यस्मिन् स्थले गच्छति पदसमभिव्याहारात् इव शब्देन गमनकर्तृत्वं भवता गमनकर्तृत्वरूपसादृश्यम् उच्यते इव शब्देन इत्युक्तं सत्यं। परन्तु चन्द्रः इव मुखम् इत्यत्र नाम धात्वर्थः एव नास्ति, तत्र क्रियासादृश्यम् उच्यते। पूर्वं चैत्रः इव मैत्रः गच्छति इत्यत्र मैत्रस्य या क्रिया तत् सजातीया क्रिया चैत्रस्याप्यस्ति इत्यत्र तात्पर्यम्। अत्र तावत् इव शब्दः नामसमभिव्याहृतः अस्ति। पूर्वम् एतदासीत् तत्र क्रियामादाय, इदानीं तथा नास्ति। अत्र नामसमभिव्याहृत इव शब्दः अस्ति, तत्र काचन क्रिया नास्ति। चन्द्रः इव मुखम् अत्र कथं प्रतिपाद्यते इति शङ्का स्यात्। तदर्थमुच्यते इत्यादावपि अस्ति इति क्रियापदाध्याहारस्य आवश्यकत्वात् अस्तिर्भवन्ति परः प्रथमपुरुषे अप्रयुज्यमानोऽप्यस्ति इति स्मृत्या अस्ति इति क्रियापदाध्याहारः आवश्यकः। तर्हि आह्लादकत्वावच्छिन्न सत्ताश्रयत्वरूप कर्तृभिधानं तत्र वक्तुं शक्यते। अत्र अस्ति इत्यध्याह्रियते। चन्द्रः इव मुखमस्ति,
इत्यत्र अस्ति इत्यनेन किं बुध्यते आह्लादकत्वावच्छिन्न सत्ताश्रयत्वम् इत्येवं तत्र अर्थः अस्ति इत्यत्र सत्ताश्रयत्वम् इत्यर्थः भवति इव तादृश अस्ति इति अस्ति नाम अस्ति धातुरस्ति इति कृत्वा इव शब्देन किं लक्ष्यते इति चेत् आह्लादकत्वावच्छिन्न सत्ताश्रयत्वम् इति इव शब्देन लक्ष्यते नाम इव शब्दस्य अर्थः स्वीक्रियते तर्हि आह्लादकत्वावच्छिन्न सत्ताश्रयत्वरूपं कर्तृत्व अभिधानं तत्र सुलभतया वक्तुं शक्यते अतः इव शब्देन मुखम् इत्यत्र प्रथमा अस्ति इति आख्यातेन कर्तुरभिधानात् मुखम् इत्यत्र प्रथमा वक्तुं शक्यते आश्रयत्वरूपं कर्तृत्वं तत्र अस्ति इति मुखम् इत्यत्र प्रथमा वक्तुं शक्यते चन्द्रः इत्यत्र प्रथमा तु इव शब्देन आह्लादकत्वावच्छिन्न सत्ताश्रयत्वं लक्ष्य बुध्यते अस्तिपदसमभिव्याहारात् अस्तिपदमध्याहृतम् अतः एवं वक्तुं शक्यते तर्हि सत्ताश्रयत्वम् आश्रयत्वरूपं कर्तृत्वम् इति लब्धम् अतः चन्द्रः इत्यत्रापि इव शब्देन कर्तुरभिधानमस्ति इति कृत्वा चन्द्रसम्बन्धी कर्तृत्व अभिधानमस्ति इति कृत्वा चन्द्रपदादनन्तरं प्रथम उपपादयितुं शक्यते इत्येवं चन्द्रः इव मुखमित्यादावपि अस्ति इति क्रियापदाध्याहारस्य आवश्यकत्वात् आह्लादकत्वावच्छिन्न सत्ताश्रयत्वरूप कर्तृभिधानम् अत्रापि उपपादयितुं शक्यते इति इत्येतावन्मात्रं न मया अन्यत्रापि उपपादनं कर्तुं शक्यते अत एव त्वाप्रत्ययेनापि समानकर्तृकत्वाभिधानात् चैत्रः पक्त्वा चैत्रो भुङ्क्ते इत्यत्र आद्यचैत्रपदेऽपि प्रथमोपपत्तिः सर्वत्र मया प्रथम उपपादयितुं शक्यते चैत्रः पक्त्वा चैत्रो भुङ्क्ते चैत्रो भुङ्क्ते इत्यत्र नैयायिकेनापि वक्तुं शक्यते तत्र चैत्रो भुङ्क्ते इत्यत्र आख्यातेन भुङ्क्ते इत्यत्र आख्यातेन कर्तृगतसंख्या भेदा अस्ति इति कृत्वा चैत्रः द्वितीयचैत्रशब्दस्य प्रथम सुलभतया उपपादयितुं शक्यते प्रथमचैत्रपदस्य तत्र प्रथमा कथम् इति पक्त्वा अत्र तावत् समानकर्तृत्वं पूर्वकालत्वम् अयं संसर्गः अस्ति तत्र अभिधानं नास्ति नैयायिकमतानुरोधेन उच्यते मया तत्र नैयायिकेन अन्ततो गत्वा कर्तृगतसंख्यायाः कर्तुर्वा यत्र अभिधानमस्ति तत्र प्रथम अत्र पक्त्वा इत्यत्र कर्तृगतसंख्यायाः अपि अभिधानं नास्ति अव्ययेन कर्तुः अपि अभिधानं नास्ति किमर्थं समानकर्तृकत्वम् इति संसर्गः अस्ति तेषां मते अतः तत्र चैत्रः इत्यस्मिन् स्थले प्रथम न स्यात् पूर्वोक्तपक्षे अस्मन् मते तु वक्तुं शक्यते किमर्थं त्वाप्रत्ययेनापि समानकर्तृकत्वाभिधानात् समानकर्तृकयोः पूर्वकाले इत्यनेन अत्र प्रकारविधय समानकर्तृकत्वं स्वीक्रियते त्वाप्रत्ययस्य अर्थः शक्यार्थः न तु संसर्गविधया समानकर्तृकत्वम् अत्र त्वाप्रत्ययेन बुध्यते अतः समानकर्तृकत्व अभिधानमस्ति इति कृत्वा इत्यत्र आद्यचैत्रपदेऽपि चैत्रः पक्त्वा इत्यत्र चैत्रपदेऽपि प्रथम उपपादनं सुलभतया कर्तुं शक्यते कर्तुः अभिधानमस्ति इति कृत्वा यदि भवता चैत्रः पक्त्वा चैत्रो भुङ्क्ते इत्यत्र त्वाप्रत्ययेन कर्तुः अभिधानमस्ति इति कृत्वा चैत्रपदस्य प्रथम व्यवस्थाप्यते तर्हि भवताम् अन्यत्र श्रमः अस्ति चैत्रेण पक्त्वा चैत्रेण भुज्यते इत्यस्मिन् स्थलेऽपि पक्त्वा इति शब्दः अस्ति तत्रापि कर्तुः अभिधानमस्ति तर्हि चैत्रेण इति तृतीया न स्यात् चैत्रः पक्त्वा चैत्रेण भुज्यते इति प्रयोगः स्यात् चैत्रः पक्त्वा चैत्रेण भुज्यते इति अपप्रयोगः एव अस्ति अतः भवता त्वाप्रत्ययेन समानकर्तृकत्वम् इति अर्थः तर्हि कर्तुरभिधानमस्ति तस्मात् तत्र चैत्रः पक्त्वा इत्यत्र यदि प्रथम उपपाद्यते चैत्रेण पक्त्वा चैत्रेण भुज्यते इत्यत्र प्रथम चैत्रशब्दादनन्तरं तत्र आद्यचैत्रशब्दादनन्तरं तत्र प्रथमविभक्तिः स्यात् तद्वारणार्थं भवता किं वक्तव्यं पक्त्वा इत्यत्र अस्मिन् स्थले समानकर्तृत्वं संसर्गविधया भासते इत्यादि वक्तव्यं कर्तुरभिधानं नास्ति इति वक्तव्यं तथा सति चैत्रः पक्त्वा चैत्रो भुङ्क्ते इत्यत्रापि चैत्रः इत्यत्र आद्यचैत्रशब्दस्य प्रथमविभक्तिः भवतां मते पुनः न स्यात् कुशकाशावलम्बनं न कर्तव्यम् एकत्र संसर्गविधया समानकर्तृत्वं भासते कर्तृकत्वं भासते अन्यत्र पदार्थविधय इत्यादि भवता न वक्तव्यम् चैत्रः पक्त्वा इत्यत्र पदार्थविधया भासते
चैत्रेण पक्त्वा इत्यस्मिन् स्थले संसर्गविधिरासमानकर्तृकत्वं भासते इति तु कुशकाशावलम्बनं न कर्तव्यम्। एका काचन रीतिराश्रयणीया। यदि पदार्थविधिरा भासते इत्युच्यते चैत्रेण पक्त्वा इत्यत्र श्रमः। यदि संसर्गविधिरा भासते इत्युच्यते चैत्रः पक्त्वा इत्यत्र श्रमः। अतः उभयतः पाशारज्जुः भवति किल भवतं मते इति शङ्का। न च एवं त्वाप्रत्ययेन समानकर्तृकत्वं बुध्यते इति भवता स्वीक्रियते चेत् एवं चैत्रेण पक्त्वा चैत्रेण भुज्यते इत्यत्र आद्यचैत्रपदे तृतीयानापत्तिः। चैत्रेण पक्त्वा इत्यत्र तत्र तृतीया न स्यात्। तृतीयप्रयोगः इष्यते तन्न स्यात्। किमर्थं? त्वाप्रत्ययेन कर्तुरुपादानात् इति वाच्यं। तत्र त्वा इत्यत्र कर्तुः उपादानमस्ति इति कृत्वा तत्र प्रथमा न स्यात्। न क्षन्तव्यः, तृतीया न स्यात्। उपादानं कर्तुरभ्युधानमस्ति इति कृत्वा प्रथमा स्यात्, तृतीया न स्यात् इति शङ्का। तत्र उच्यते तत्र आत्मानम् आत्मना वेत्सि अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्यादिवत् करणत्वस्य तृतीयार्थत्वात्। अन्यथापि मया तृतीया उपपादयितुं शक्यते। आत्मानम् आत्मना वेत्सि कुमारसम्भवे अस्ति। आत्मानम् आत्मना वेत्सि, भवान् स्वं स्वेनैव जानासि इत्यर्थः। तर्हि तत्र आत्मानमिति कर्म, आत्मना वेत्सि। कः आत्मा? आत्मा आत्मानम् आत्मना वेत्सि, स्वं स्वयं स्वमेव स्वेनैव जानाति इति इत्यस्ति। आत्मा एव कर्म, आत्मा एव कर्ता, आत्मा एव करणम् इत्येवम्। अत्र तावत् आत्मना वेत्सि इत्यस्ति कर्तरिप्रयोगः। तर्हि अत्र आत्मना वेत्सि इति कर्तरिप्रयोगे आत्मा एव कथं तत्र तृतीयविभक्तिं प्राप्नोति इति चेत् तत्र करणे तृतीया अस्ति। आत्मकरणकज्ञानम्। भवान् भवन्तं भवतैव जानाति इत्येवम्। अतः यथा अत्र आत्मना इति करणे तृतीया अस्ति इति काव्यप्रयोगः। वैदिकः प्रयोगोऽपि तथा वर्तते इति अग्रे उच्यते। अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी। देवता चिन्तयति, अनेन जीवेन आत्मना अनुप्रविश्य, तादृशशरीरादिकम् अनुप्रविश्य, शरीरपिण्डादिकम् अनुप्रविश्य, अनेन जीवेन आत्मना अनुप्रविश्य कर्तरिप्रयोगः अस्ति। तस्मात् अनेन जीवेन आत्मना इति कथं स्यात् इति करणे तृतीया। आत्मजीवरूप करणद्वारा प्रविश्य नामरूपे व्याकरवाणी। अस्य इदं नाम, इदञ्च अयञ्च आकारः, इदञ्च रूपमित्येवं रूपेण अहं व्याकरवाणी इत्येवं देवता चिन्तयति। छान्दोग्योपनिषदि अस्ति। तत्र यथा जीवेन आत्मना इत्यत्र करणे तृतीया अस्ति, तद्वदत्रापि करणे तृतीया इति वक्तुं शक्यते। इत्यादिवत् करणत्वस्य तृतीयार्थत्वात् इति एवं रीत्या तत्र उपपादनं कृत्वा चैत्रेण पक्त्वा चैत्रेण भुज्यते इत्यस्मिन् स्थले पक्त्वा इत्यत्र कर्तुः अभिधानं भवतु नाम, तथापि चैत्रेण इति करणत्वाभिप्रायेण तृतीया। कर्तृ अभिप्रायेण न, तत्र करणत्वम् अभिप्रेत्य तृतीया विभक्तिरस्ति। अतः चैत्रेण पक्त्वा चैत्रेण भुज्यते इति प्रयोगः सुलभतया उपपादयितुं शक्यते करणार्थकत्वमादाय इत्येवं मम मते तत्र अनुपपत्तिर्नास्त्येव। उभयतः पाशारज्जुः आपादिता आसीत्, तन्नास्ति। चैत्रः पक्त्वा इत्यत्र समानकर्तृकत्वं पदार्थविधेनैव भासते, अत एव चैत्रः इति तत्र प्रथमा भवति। चैत्रेण पक्त्वा इत्यत्र समानकर्तृकत्वं पदार्थविधेन भासते चेदपि चैत्रेण इति या तृतीया अस्ति सा करणत्वार्थिका अस्ति इति कृत्वा तत्र अनुपपत्तिर् मम मते नास्ति। अतः अन्ततो गत्वा कर्तुः अभिधानं प्रथमप्रयोजकं, कर्त्राद्यभिधानं प्रथमप्रयोजकं, कर्त्राद्यनभिधानं द्वितीयादिविभक्तिप्रयोजकम् इत्येवमेव उच्यते चेत् सर्वत्र गच्छति गम्यते इति तिङ्स्थले वा भवतु, अनन्तरम् अन्यस्मिन् स्थले तत्र कृत्प्रत्ययस्थले निपातस्थले वा भवतु, चैत्रः इव इत्यादिस्थले वा भवतु, पक्त्वा इत्यादिस्थले वा भवतु, सर्वत्र उपपादनं कर्तुं शक्यते। अतः अनुपपत्तिः न काचन अस्ति इत्येवं मीमांसकानां मतम् अत्र निरूपितं। तदुत्तरकाले व्याख्यानमस्ति, तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।